मानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरप्रकाशात्मा प्रतापनः रुद्रस्रष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशुर्भवो भानु शशबिन्दुस्वरेश्वरः औषधम् जगदनन्तयुत इष्टो विशिखरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देव श्रीधर्मः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धे परमस्पष्टः तुष्टः पुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठ